ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। वयम् अग्रे पठामः। सिद्धान्तकौमुद्याः तत्पुरुषप्रकरणे स्मः। गतपाठे अस्माभिः बहुवचन संज्ञाविधायकं सूत्रम् अस्मदोद्वयोश्च इति पठितम्। तत्रैव एकं वार्तिकं सविशेषणस्य प्रतिषेधः इति। ततश्च फल्गुनी प्रोष्ठपदानां च नक्षत्रे इति सूत्रं पठितम्। तस्य प्रत्युदाहरणानि अपि दृष्टानि। ततः परं तिष्य पुनर्वस्वोर्नक्षत्रद्वन्द्वे बहुवचनस्य द्विवचनं नित्यम् इति बहुवचनस्य द्विवचन विधायकं सूत्रं पठितम्। तदनन्तरं सनपुंसकम् इति सूत्रं पठितम्। सनपुंसकम् इत्यस्य सूत्रस्य उदाहरणानि तत्र दृष्टानि। समाहारद्विगुः, समाहारे यः द्विगुः यश्च द्वन्द्वः सः नपुंसकसंज्ञां लभते। परवल्लिङ्गतायाः अपवादः अयम्। अधुना वयं प्रकृते स्थितम् एकं वार्तिकं पठामः। नाम अस्य सूत्रस्य अपवादवार्तिकं भवति। तत्र समाहारे यः द्विगुः सः द्विगुः नपुंसकलिङ्गे भवति इत्युक्तम्। परन्तु अकारान्तोत्तरपदः यः द्विगुः अस्ति सः द्विगुः तु स्त्रियाम् इष्टः इति इदानीम् उच्यमानं वर्तते। वार्तिकम् एवमस्ति। अकारान्तोत्तरपदो द्विगुः स्त्रियामिष्टः इति। नाम तादृशः द्विगुः अकारः अन्ते अस्ति यस्य सः अकारान्तः। अकारः अन्ते अस्ति यस्य तद् अकारान्तम्। अकारान्तम् उत्तरपदं यस्य सः अकारान्तोत्तरपदः। सः कः? सः द्विगुः। एवं किल? नाम तादृशः द्विगुः यस्य उत्तरपदम् अकारान्तोत्तरत्वं भजते, न अकारान्तोत्तरपदत्वं भजते इति। सः द्विगुः तु स्त्रियामेव इष्टः इति उच्यते। तर्हि तत्र तदेव व्याख्यात्रापि इदमेव उच्यते। अकारान्तम् उत्तरपदं यस्य इत्येवं रीत्या विग्रहः कर्तव्यः इत्यर्थः। सनपुंसकम् इत्यस्य अपवादः, सनपुंसकम् इत्यस्य अपवादः अयं भवति। किमुदाह्रियते? पञ्चमूली इति उदाह्रियते। पञ्चानां मूलानां समाहारः। मूलं नाम वृक्षस्य अधोभागः भूमौ यः भवति सः मूलम् इति कथयामः। तस्य विषये उच्यते। तर्हि पञ्चानां मूलानां समाहारः। समाहारद्विगुः तत्र भवति। तद्धितार्थोत्तरपदसमाहारे च स्त्रीत्वं प्रकृतवार्तिकेन। पश्यन्तु, अत्र पूर्वपदं किमस्ति? पञ्चन। उत्तरपदं किमस्ति? मूल। पञ्चन इत्यस्य नकारलोपः भवति। तर्हि अपि च द्विगुसमासः अत्र वर्तते। तर्हि अस्य द्विगुसमासस्य उत्तरपदं यद् वर्तते तद् तद् अकारान्तत्वं भजते। अकारान्तत्वम् अस्ति इति कृत्वा एतेन तत्र तस्य स्त्रीत्वं विधीयते एतेन वार्तिकेन। ततः
द्विगोः इति ङीप् द्विगोः इत्यनेन सूत्रेण तत्र ङीप् विधानं भवति। द्विगोः इति च सूत्रम् अस्माभिः स्त्रीप्रत्ययप्रकरणे पठितम्। पञ्चमूल इ अकारलोपः भवति यस्येति च इत्यनेन लकारोत्तरवर्ती यः अकारः तस्य लोपः भवति। पञ्चमूल इ पञ्चमूली इति रूपं सिद्ध्यति। एवं तत्र एवमेव त्रयाणां लोकानां समाहारः त्रिलोकी इत्यादीनि रूपाणि अस्माभिः निर्मीयन्ते खलु, तानि सर्वाणि एवमेव। अत्र इतोपि एकं वार्तिकम् एवं भवति। आबन्तो वा एवम् आप अन्ते यस्य सः आवन्तः। नाम कथम् अर्थः वक्तव्यः, गतवार्तिकेन सह सम्बन्धः वर्तते। नाम आवन्तोत्तरपदो द्विगुः वा स्त्रियाम् इष्टः, नाम विकल्पेन स्त्रियां भवति इति अर्थः। गतवार्तिकेन सह गतवार्तिकप्रसङ्गम् अत्र पुरस्कृत्य अस्य वार्तिकस्य तत्र अर्थः कर्तव्यः। स्त्रियां वेति वक्तव्यम् इत्यर्थः। तदा व्याख्यात्रापि सः अर्थः उक्तः। उदाहरणद्वयमायाति। किं पञ्चखट्वम् पञ्चखट्वी इत्येवं रीत्या समाहारद्विगुः भवति। पञ्चानां खट्वानां समाहारः पञ्चखट्वा इति लभ्यते खलु, प्रातिपदिकसंज्ञासुब्लुक् इत्यादिकं कृत्वा। तद्धितार्थोत्तरीत्यनेन च तत्र समाहार द्विगुः। तर्हि विकल्पेन स्त्रीत्वं नाम तर्हि पक्षे स नपुंसकम् इत्यनेन नपुंसकत्वमपि भवति। यदा तस्य एव अपवादप्रपञ्चः एतद्वार्तिकेन पठ्यमानः वर्तते खलु, तत्र विकल्पः कृतश्चेत् तर्हि यस्य बाधकम् इदं वार्तिकं तस्य पक्षे प्रवृत्तिः अवगन्तव्या। अतः तत्र यस्मिन् पक्षे स्त्रीत्वं भवति तत्र तु पञ्चखट्वी इति आयाति। स्त्रीत्वे सति तत्र द्विगोः इत्यनेन ङीप् भवति, आ इत्यस्य लोपः भवति, पञ्चखट्वी इति सिद्ध्यति। एवं ततश्च परन्तु आ इत्यस्य लोपः न भवति खलु। अत्र आदौ गोस्त्रियोरुपसर्जनस्य इत्यनेन आदौ ह्रस्वः कर्तव्यः, पञ्चखट्व इति कर्तव्यम्। तदनन्तरं यस्य इत्यनेन लोपः भवति, पञ्चखट्व इ पञ्चखट्वी। ततः सुप्रत्ययः हल्ङ्यादिना तस्य लोपः पञ्चखट्वी इति रूपं सिद्ध्यति। पक्षे तु यत्र तु नपुंसकत्वं वर्तते तत्र तु नाम स नपुंसकमित्यनेन नपुंसकत्वमेव। तत्र तु गोस्त्रियोरुकेन ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वः तत्र कर्तव्यः। अतः पञ्चखट्व सु तस्य स्थाने अम् पूर्वरूपं पञ्चखट्वम् इति रूपं सिद्ध्यति। व्याख्यात्रा नपुंसकलिङ्गस्य विषये आदौ उक्तं, यतः मूले अपि नपुंसकस्य उदाहरणम् आदौ दत्तं। नपुंसके ह्रस्वः उक्तमेव। तदनन्तरं स्त्रीलिङ्गपक्षस्य उदाहरणं ददाति, पञ्चखट्वीति। उपसर्जनह्रस्वत्वे अदन्तात् द्विगोः इति स्त्रीत्वपक्षे ङी इति तद् गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः भवति। एवञ्च तत्र अकारान्तोत्तरपदद्विगुः स्त्रियाम् इष्टः, आवन्तस्तु विकल्पेन इष्टः इति एतद्वार्तिकद्वयेन तत्र उदाहरणानां सन्नियमनं क्रियते। अन्यथा सर्वत्रैव स नपुंसकम् इत्यनेन नपुंसकत्वं प्राप्यमाणम् आसीत्। अस्मिन्नेव क्रमे तत्र विशेषविधानं वक्ति अग्रिमं वार्तिकम् इत्थं भवति।
अनो नलोपश्च वादिगुः स्त्रियाम् इति। अनः इति आवर्तते इति। अनः इत्यस्य आवृत्तिम् अत्र कुर्मः। वारद्वयं पठित्वा तत्र वार्तिकस्य अर्थः कर्तव्यः इत्यर्थः। एकं प्रथमया विपरिणितं द्विगुः इत्यत्र अन्वेति। अनः अनः इति तत्र षष्ठ्यन्तम् अस्ति वस्तुतः। अनः नलोपश्च नाम अन् इत्यस्य अन्नन्तस्य नलोपः भवति इत्यर्थः वक्ष्यति वार्तिकस्य अर्थः अपि वक्ष्यति। एकं प्रथमया विपरिणतं द्विगुरित्यत्र अन्वेति। द्विगुः इत्यत्र नाम वार्तिके एव पठितः यः द्विगुः इति शब्दः, द्विगुः इति पदं यत् पठितं तत्र आवृत्तस्य तत्र अन्वयः ज्ञातव्यः। तेन द्विगुः इत्यनेन सह सम्बन्धः ज्ञातव्यः। आवर्तते नाम तस्य इतोपि एकवारम् आवृत्तिः कर्तव्या, ततः वार्तिकस्य अर्थः स्फुटः ज्ञातव्यः इत्यर्थः। तदन्तविधिः प्रकृते भवति। वार्तिकस्य अर्थः क्रियते अन्नन्तः द्विगुः स्त्रियां वा स्यात् नाम तादृशः द्विगुः यस्य अन्ते अन् इति अस्ति सः स्त्रीलिङ्गे विकल्पेन भवति। वा स्त्रियाम् इत्युक्तं खलु। वा च द्विगुः स्त्रियाम्। अपरं किमुक्तं तत्र अनो नलोपश्च, तस्य अर्थः इत्थं ज्ञातव्यः। अनो नस्य लोपः स्यात् इत्यर्थः। नाम अनः यः नकारः वर्तते नाम अन्नन्तं यत् पदं तस्य यः नकारः वर्तते तस्य लोपः भवति। वाग्रहणं स्त्रियाम् इत्यत्रैव सम्बध्यते। वार्तिके यद् वाग्रहणं कृतं वर्तते तस्य सम्बन्धः स्त्रियां केवलम् इत्यत्र एव वर्तते, न तु नलोपेऽपि। नकारलोपसन्दर्भे नलोपस्य नाम वाग्रहणं नलोपे नान्वेति। नाम नलोपस्तु स्त्रियाम् अस्त्रियाम् उभयत्रापि भविष्यति। स्त्रीपक्षेऽपि नलोपः भविष्यति, अस्त्रीपक्षेऽपि नलोपः भविष्यति। अनः नलोपविकल्पः अत्र नास्ति, परन्तु स्त्रीत्वस्य एव प्रकृते विकल्पः वर्तते। अनोनस्य लोपः स्यात् इत्यर्थः। नाम अनः यः नकारः तस्य लोपः भवति। षष्ठी अस्ति तत्र अनः, षष्ठ्यन्तत्वात् तत्र अन्त्यस्य अलः न इत्यस्य एव लोपः तत्र अवगन्तव्यः। न किं मया मिक्स् कृता पङ्क्तिः। पुनः वदामि कथं पङ्क्तिः आसीत्। वाग्रहणं स्त्रियाम् इत्यत्रैव सम्बध्यते। अस्तु, न तु नलोपेऽपि। नलोपसन्दर्भे वाग्रहणं न भवति। नाम स्त्रियां वा अस्त्रियां वा नकारस्य लोपः तु उभयत्रापि भविष्यति। तेन अग्रे कथयति तेन स्त्रीत्वाभावेऽपि न लोपः, अतः स्त्रीत्व अभावपक्षेऽपि न लोपः भविष्यत्येव इत्यर्थः। अस्तु, अग्रे उदाहरणं कथयति। पञ्चतक्षम् इति उदाहरणद्वयं निर्मातव्यं। तत्र कथयति पञ्चां तक्षणां समाहारः इति द्विगुः। तक्षन् इति शब्दः खलु भवति, अतः तत्र समाहारद्विगुः पञ्चन् आं तक्षन् आं तक्षन् इति शब्दः तत्र भवति। इत्यवस्थायां समासः तद्धितार्थोत्तर इत्यनेन प्रातिपदिकसंज्ञा सुबुलुक् नलोपः पञ्चन् इत्यत्र विद्यमानस्य नलोपः पञ्च तक्षन् प्रकृतवार्तिकेन स्त्रीत्वं विकल्पेन नलोपः नाम तक्षन् इत्यत्र विद्यमानः यः न तस्य लोपः अनेन वार्तिकेन। पूर्वं विद्यमानः पञ्चन् इत्यस्य विद्यमानः लोपः नलोपः प्रातिपदिकान्तस्य इत्यनेन। द्विगोः इति ङीप् इति भावः। द्विगोः इत्यनेन ङीप् क्रियते। तर्हि पञ्चतक्ष ई इत्यवस्थायां तक्ष इत्यत्र अकारलोपः। पञ्चतक्ष ई पञ्चतक्षी पुनः सुप्रत्ययः हल्ग्यादिना सोर्लोपः पञ्चतक्षी इति सिद्ध्यति इत्यर्थः।
पक्षे नपुंसकत्वं नाम विकल्पेन स्त्रियाम् इत्युक्तं खलु, अतः सनपुंसकम् इत्यनेन पक्षे नपुंसकत्वं भवति तद् कथयति। समाहारद्विगुः, अत्रापि पूर्वतसमाहारद्विगुः वार्तिकेन विकल्पेन स्त्रीत्वं विहितम् इति कृत्वा पक्षे सनपुंसकम् इति नपुंसकत्वं न लोपः इति भावः, वार्तिकेनैव न इत्यस्यापि लोपः भवति। तत्र पञ्चतक्ष न लोपे सति पञ्चतक्ष इत्येव लभ्यते, तस्य च नपुंसकत्वात् सु अम् पूर्वरूपं पञ्चतक्षम् इति रूपं सिद्ध्यति। तत्र कथयति, कश्चन विचारः उच्यमानः अस्ति। न च अन्तर्वर्तिनीं विभक्तिम् आश्रित्य तक्षन् शब्दस्य सुबन्तत्वेन पदत्वात् न लोपः प्रातिपदिकान्तस्य इत्यनेन न लोपः भविष्यति वाच्यम्। नाम यथा पञ्चनित्यस्य न लोपः क्रियमाणः वर्तते, तद्वदेव तक्षनित्यस्यापि न लोपः क्रियताम्, न लोपः प्रातिपदिकान्तस्य इत्यनेन कुतः वार्तिकेन तस्य न लोपापेक्षा। नाम सत्यं, परन्तु तथा अत्र तेन न लोपः न वक्तव्यः। कुतः कथयति, उत्तरपदे च, तत्र एवं भवति, उत्तरपदे चापदादिविधौ इत्थमस्ति न्यायः इति प्रत्ययलक्षणनिषेधात्। उत्तरपदे च अपदादिविधौ कर्तव्ये तत्र प्रत्ययलक्षणं न भवति, प्रत्ययलक्षणस्य निषेधः उच्यते। तस्य अर्थः नाम उत्तरपदत्वे सति अपदादिविधौ, न पदादिविधिः अपदादिविधिः, एषः अपदादिविधिरेव अस्ति, न लोपविधिः। अपदादिविधौ कर्तव्ये प्रत्ययलक्षणत्वं न भवति। यत्र तु उत्तरपदत्वं नास्ति, साक्षात् एकमेव पदम् अस्ति, तत्र तु न लोपः इत्यनेन भवितुम् अर्हति। अथवा पूर्वपदम् अस्ति, तत्र तु न लोपः इत्यनेन तत्र न लोपः भवितुम् अर्हति इति प्रत्ययलक्षणनिषेधात्। एतेन प्रत्ययलक्षणस्य तत्र निषेधः ज्ञातव्यः इति अस्य वचनस्य अर्थः। तथा चेत् प्रत्ययलक्षणत्वेन प्रकृते यदि प्रत्ययस्य नाम तत्र स्थितिरेव न जाता, तर्हि न लोपः प्रातिपदिकान्तस्य इत्यस्य प्रवृत्तिः एव न भविष्यति। यतः प्रत्ययलक्षणे सत्येव पदत्वं सम्पत्स्यति। यतः न लोपः प्रातिपदिकान्तस्य इत्यस्य कृते तत्र तादृशस्य एव नकारस्य लोपं न लोपः प्रातिपदिकान्तस्य इति सूत्रं कर्तुं शक्नोति, यस्य पदसंज्ञापि भवति प्रातिपदिकसंज्ञापि भवति। परन्तु प्रकृते प्रातिपदिकत्वं तु अस्ति, पदत्वं तदा स्यात् यदि लुप्तः प्रत्ययः प्रत्ययलक्षणत्वेन तत्र अस्माभिः आश्रियेत। परन्तु एतन्न्यायबलात् उत्तरपदे चापदादिविधौ तत्र प्रत्ययलक्षणनिषेधः कृतः वर्तते। तस्य तेन प्रत्ययलक्षणनिषेधस्य तु अन्यत्र अन्यानि प्रयोजनानि सन्ति। अतः प्रकृते तस्य प्राप्तिः जाता। प्राप्तौ सति न लोपः इत्यनेन न लोपः प्रातिपदिकान्तस्य इत्यनेन न लोपः न प्राप्यमाणः अस्ति। कुतः? पदत्वाभावात्। अतः प्रकृतवार्तिकेन न लोपः अपि उच्यते इत्यर्थः। एवञ्च अन्येषु अपि अन्नन्तेषु एषा व्यवस्था अवगन्तव्या। अनो न लोपश्च वादिगुः स्त्रियाम् इत्यनेन विकल्प स्त्रीत्व व्यवस्था न लोप व्यवस्था च इति। अन्नन्तानि प्रातिपदिकानि अन्यानि अपि बहूनि सन्ति खलु, कर्मन् पर्वन् इत्यादीनि। पञ्चानां पर्वणां समाहारः पञ्चपर्वी, पञ्चपर्वम् एवं वक्तुं शक्नुमः। अन्यत् किमपि बुद्धौ मम अस्ति एकः शब्दः कर्मन्। पञ्चानां कर्मणां समाहारः पञ्चकर्मी अथवा पञ्चकर्मम्
एवम् एवमेव अन्ये अपि गृहीतुं शक्यन्ते। भवतु। इदानीं सनपुंसकस्य इति तत्र नपुंसकलिङ्गत्वविधानस्य नाम द्विगोः द्वन्द्वस्य च नपुंसकलिङ्गविधानं यत् क्रियते तस्य तद्विधानस्य विकल्पपरकं वार्तिकत्रयम् एतावता पठितम्। अकारान्तोत्तरपदो द्विगुः स्त्रियामिष्टः आवन्तो वा किञ्च अनोनलोपश्च वा द्विगुः स्त्रियाम् इति। अधुना तस्य निषेधविधायकं वाक्यं वार्तिकं पठनीयं। तच्च वर्तते पात्राद्यन्तस्य न इति। पात्राद्यन्तस्य एषा व्यवस्था नास्ति भोः इत्युच्यते। नाम पात्रादिगणे केचन शब्दाः पठिताः, ते पात्रादयः शब्दाः यदि द्विगोः अन्ते भवन्ति अथवा द्वन्द्वस्य अन्ते भवन्ति तदा न किन्न स्त्रीत्वं न। अत्र क्षन्तव्यः, मया उक्तं सनपुंसकस्य इत्यस्य निषेधः, तस्य निषेधः न, परन्तु प्रथमस्य वार्तिकस्य निषेधः। सनपुंसकस्य इत्यस्य तु पोषकम् एव इदं वार्तिकम्। प्रथमं वार्तिकं किम्? अकारान्तोत्तरपदो द्विगुः स्त्रियामिष्टः इति खलु उच्यते। परन्तु अकारान्तोत्तरपदो द्विगुः अथवा अकारान्तोत्तरपदाः द्विगवः केचन, नाम द्विगुघटित पदानि कानिचन तादृशानि अपि सन्ति यानि स्त्रियां नापेक्षितानि, नपुंसकलिङ्गे एव अपेक्षितानि। अतः अकारान्तोत्तरपदद्विगुः स्त्रियामिष्टः इति वार्तिके कश्चन निषेधः उच्यते। तत्र केचन शब्दाः परिगण्यन्ते। नाम एते शब्दाः यदा उत्तरपदत्वेन तिष्ठन्ति अकारान्ताः तदा ते स्त्रियान्न परन्तु नपुंसकलिङ्गे एव भवन्ति इति पात्राद्यन्तस्य न इत्यनेन उच्यते। कथयति व्याख्याता पात्रादिर्गणः। पात्रादिः कश्चन गणः। तत्र पात्र, भुवन, युग इत्यादयः शब्दाः पठिताः वर्तन्ते। तदन्तस्य समाहारद्विगोः न स्त्रीत्वम् इति वक्तव्यम्। तस्य स्त्रीत्वं न भवति इति वक्तव्यम् इत्यर्थः। पञ्चपात्रं, त्रिभुवनं, चतुर्युगम् इत्यादीनि उदाहरणानि निर्मितानि। तत्र किं कथयति? कथं विग्रहः कर्तव्यः? पञ्चपात्राणां समाहारः। तर्हि प्रकृतेपि अकारान्तोत्तरपदो द्विगुः स्त्रियामिष्टः इत्यनेन स्त्रीत्वं प्राप्तं। पञ्चपात्री इति स्यात्, परन्तु पात्राद्यन्तस्य न इत्यनेन तस्य स्त्रीत्वस्य निषेधः कृतः। अतः सनपुंसकमिति अत्र सावकाशं भवति। सनपुंसकम् इत्यनेन नपुंसकत्वमेव भवति। कुतः? सनपुंसकत्वम् इत्यस्य बाधस्य बाधे जाते। सनपुंसकम् इत्यस्य बाधः अकारान्तोत्तरपदो द्विगुः स्त्रियामिष्टः, तस्य अपि बाधः पात्राद्यन्तस्य न। तर्हि बाधस्य बाधः जातः यदि, तर्हि अस्माकं मार्गः सरलः जातः। अतः सनपुंसकम् इति अत्र प्रवर्तते। एवमेव त्रयाणां भुवनानां समाहारः त्रिभुवनं, तत्रापि स्त्रीत्वं न, अपि तु सनपुंसकम् इत्यनेन नपुंसकत्वमेव। एवमेव चतुर्णां युगानां समाहारः चतुर्युगं, न तु चतुर्युगी। अतः अत्रापि पात्राद्यन्तत्वात् स्त्रीत्वनिषेधः। तदेव कथयति स्त्रीत्वाभावे सनपुंसकम् इति नपुंसकम् इति भावः इत्यर्थः। एवं किल? एवञ्च अयम् अकारान्तोत्तरपद इति वार्तिकस्यापि निषेधः एकः अस्माभिः पठितः। अतः पात्रादिगणपठितानां शब्दानां विशिष्टा एषा काचित् व्यवस्था ज्ञाता। अग्रे वार्तिकम् अस्ति। पुनः किं वार्तिकम्? पुण्यसुदिनाभ्याम् अह्नः क्लीबतेष्टा। पुण्यसुदिनाभ्याम्, पुण्यञ्च सुदिनञ्च पुण्य
सुदिने ताभ्यां पुण्यसुदिनाभ्याम् अह्नः यः अह्न इति शब्दः वर्तते तस्य क्लीबता नाम नपुंसकता नाम नपुंसकलिङ्गता इष्टा प्रयोगवशात् इष्यते इत्यर्थः। व्याख्यात्रा क्रियमाणः वार्तिकार्थः द्रष्टव्यः। पुण्यसुदिनाभ्यां परः यः अहन् शब्दः अह्नः तत्र षष्ठ्यन्तं वर्तते वार्तिके। अतः यः अहन् शब्दः तदन्तस्य तत्पुरुषस्य नपुंसकत्वं वक्तव्यम् इत्यर्थः। रात्राः पुंसि इत्यस्यापवादः पठितमेव पूर्वं सूत्रं तस्य अयम् अपवादः। उदाहरणं किम्? पुण्याहम् पुण्यम् अहः इति कर्मधारयः राजाः सखिभ्यश्टच् इति इत्यनेन टच् पुण्याहन् अ तिलोपः केन नस्तद्धिते इत्यनेन किल नान्तत्वमस्ति अतः किल अथवा अह्नष्टखोरेव प्रायः तेन अतः पुण्याः अ इति आयाति। तत्र अहस्रैकदेशसङ्ख्यात नैव अह्नादेशविधायकं सूत्रं किम्? अह्नो न एतेभ्यः इत्यनेन अहन् शब्दस्य अह्नादेशः प्राप्तः परन्तु उत्तमैकाभ्यां च इति अह्नादेशनिषेधः पठितमेव सूत्रम् अस्माभिः तद्। तत्र विशिष्टः सिद्धान्तः अपि ज्ञातः प्रौढञ्च व्याख्यानं तत्र अस्माभिः कृतं दृष्टं। तत्र उत्तमशब्दः पुण्यशब्दपरकः अस्तु। अतः तेन अह्नादेशस्य तु निषेधः क्रियते। अतः पुण्याः इत्येव भवति। पुण्याः इति स्थितौ रात्रान्हाः पुंसि इत्यनेन सूत्रेण पुंस्त्वं प्राप्यमाणम् आसीत् परन्तु अनेन वार्तिकेन केन पुण्यसुदिनाभ्याम् नः क्लीबतेष्टा तत्पुंस्त्वं प्रपाद्य नपुंसकता क्रियते क्लीबता क्रियते। अतः पुण्याहम् इत्येव भवति न तु पुण्याहः इति। अग्रिमम् उदाहरणं सुदिनाहम् इति। इदानीं तत्र उत्तमैकाभ्यां च इत्यत्र सुदिनाहम् इति यद् उदाहृतं तद्विषयिणी अपि स्पष्टता अत्र भविष्यति। तत्र नाम तदेव न प्राप्त नाम तदेव न प्राप्यते अह्नादेश एव न प्राप्यते तर्हि आदौ तदेव न प्राप्यते तर्हि अटचि अह्नादेशोऽपि न प्राप्यते अह्नादेशः अपि न प्राप्यते तर्हि उत्तमैकाभ्यां च इत्यस्य निषेधसमये इदम् उदाहरणं न पठनीयम् अथवा पठितं चेदपि उत्तमैकाभ्याम् इत्यनेन सह तस्य सम्बन्धः नास्ति इति कश्चन विचारः अस्माभिः तत्र उपस्थापितः। तस्य विचारस्य अत्र पूर्णतया स्पष्टता भविष्यति। सुदिनम् अहः इति कर्मधारयः टच् सुदिनाहन् केन अहः सर्वैकदेशसङ्ख्यातपुण्याचरात्रहितेन टच् तिलोपः अह्नष्टखोरेव सुदिनाः सुदिनाः इति तत्र कथयति प्रशस्तपर्यायः सुदिनशब्दः इति न पौनरुक्त्यम् सुदिनशब्दः प्रशस्तपर्यायः वर्तते। सुदिनशब्दः इति दिनार्थकः एव अस्ति अतः पुनरुक्तिः भवति खलु सुदिनं चैतत् अहश्च अहन् इत्यस्यापि दिनार्थः एव सुदिनम् इत्यस्यापि दिनार्थः एव अतः पुनरुक्तिः भवति। कथमेवं कर्मधारयः अत्र क्रियमाणः वर्तते पुनरुक्तिदोषाय किल
पुनरुक्तिर्दोषाय किल इति चेत् तत्र उच्यते अयं विचारः पूर्वमपि पठितः आसीत् उत्तमैकाभ्याम् इत्यत्र उदाहरणसमये। नाम प्रकृतिसुदिनशब्दः प्रशस्तपर्यायः, नाम प्रसिद्धं दिनं, प्रसिद्धम् अहः इति अर्थः अत्र ज्ञातव्यः। अतः इति कृत्वा तत्र पौनरुक्त्यं तु नावगन्तव्यम् इत्यर्थः। एवमेव प्रशस्तार्थे वयम् अन्यत्रापि प्रयोक्तुं शक्नुमः सुदिनशब्दम्। अतः प्रकृतेऽपि तत्र रात्राः पुंसि इत्यनेन तत्र पुंस्त्वं प्राप्तं, परन्तु प्रकृतवार्तिकेन तस्य नपुंसकत्वमेव विधीयते। तर्हि पश्यन्तु, अत्र प्रक्रियाक्रमः यः दर्शितः तत्र अह्नादेशः न चर्चितः। अतः तत्र उत्तमैकाभ्यां च इत्यत्र अह्नादेश प्राप्तिः न मन्तव्या, अपि च तस्य उत्तमैकाभ्यां च इत्यनेन निषेधप्रसङ्गः अपि तत्र न कर्तव्यः इति। तत्र सामान्येन उक्तं व्युत्पादनीयं तावदेव। प्रकृते तु विशेषेण तस्य प्रयोजनम् अस्ति एव। एवञ्च पुण्याहं सुदिनाहम् इति रूपद्वयम् अस्माभिः दृष्टम्। अधुना वयम् अग्रिमं वार्तिकं पश्यामः। अग्रे वार्तिकं वर्तते पथः सङ्ख्याव्ययादेः इति। पथः इति षष्ठ्यन्तं पदं संख्याव्ययादेः, संख्या च अव्ययं च संख्याव्यये, संख्याव्यये आदौ यस्य सः संख्याव्ययादिः तस्य संख्याव्ययादेः इति। नपुंसकत्वं वक्तव्यम् इति शेषः। नाम तादृशः पथ इति शब्दः कृतसमासान्तः यस्य आदौ पथिन् इति शब्दः कृतसमासान्तः, पथिन् इत्यत्र नकारान्तत्वं भवति, परन्तु समासान्तः यदा क्रियते तदा तत्र अकारान्तत्वं लभ्यते समासान्तप्रत्यययोजनवशात्। तद् अपथन् नपुंसकम् इत्यत्र अस्माभिः सूक्ष्मतया चर्चितमेव। कथम् अकारान्तत्वं लभ्यते समासान्तस्य योजनेन टिलोपादिकं च विधाय। एवं तत्र कथयति तत्र वार्तिकस्य अर्थः मूले स्वयमेव कृतः वर्तते। संख्याव्ययादेः परः कृतसमासान्तः पथशब्दः क्लीबम् इत्यर्थः। स्पष्टः एव वार्तिकस्य अर्थः। नपुंसकत्वं वक्तव्यम् इति शेषः इति व्याख्याता वदन् अस्ति। समानः एव विषयः। संख्याव्ययेति समाहारद्वन्द्वः। संख्याव्ययेति, संख्या च अव्ययं च संख्याव्ययं, संख्याव्ययम् आदौ यस्य। अग्रे कथयति किम्? संख्याव्ययम् आदिः इति कर्मधारयः। नाम संख्याव्ययेति इति समाहारद्वन्द्वः वर्तते। नाम संख्याः अव्ययं च संख्याव्ययम्, संख्याव्ययम् आदिः इति कर्मधारयः। संख्याव्ययम् आदिश्च इति वा? कर्मधारयस्य स्वीकर्तव्यायां कः विशेषः? पथः संख्याव्ययादेः। नाम संख्याव्ययं च आदिश्च संख्याव्ययादिः
इति उक्त्वा कर्मधारयः कर्तव्यः इति अर्थः वा? परन्तु तथा अर्थकरणे तु संख्या आदिः अथवा अव्ययम् आदिः यस्य तादृशस्य पथिन्नन्तस्य तत्र नपुंसकत्वं समासान्तस्य पथिन्नित्यस्य नपुंसकत्वं भवति इति अर्थः कथं लभ्येत? संख्याव्ययम् आदिः इति कर्मधारयः इत्युच्यते। नाम वार्तिके यत् पठितं किं संख्याव्ययादेः इति। संख्याव्ययञ्च आदिश्च कर्मधारयः यदि आश्रयणीयः तर्हि संख्याव्ययम् आदिः। यतः कृष्णश्चासौ सर्पश्च इति खलु कथयामः। तर्हि संख्याव्ययञ्चैतद् आदिश्च अथवा पूर्ववैयाकरणः इत्यत्र यथा समाहारः कृतः पूर्वश्चासौ वैयाकरणश्च तद्वद् अत्रापि संख्याव्ययञ्च आदिश्च। तर्हि आदौ समाहारद्वन्द्वम् उक्त्वा ततः कर्मधारयकथने किं स्वारस्यमिति एकवारं वयम् उदाहरणानि दृष्ट्वा पुनः अत्र विचारं करिष्यामः। भवतु। दिग्योगे पञ्चमी। ओहो, तत्र षष्ठी नास्ति, पञ्चमी अस्ति। क्व संख्याव्ययादेः इत्यत्र पञ्चमी विभक्तिः वर्तते। दिग्योगपञ्चमी नाम तस्मादित्युत्तरस्य इति परिभाषाविषयः। अतएव तत्र परः इति शेषः लभ्यते। मूले किमुक्तं संख्याव्ययादेः परः नाम संख्याव्ययादेः परः कृतसमासान्तः पथशब्दः। एवं खलु? सत्यं सत्यं। तत्र समाहार कर्मधारयाश्रयणेन तत्र संगतिः कृता वर्तते। अतएव वार्तिकस्य यः अर्थः कृतः तस्य अर्थस्यापि संगतिः जायते। कथं वार्तिकस्य अर्थः कृतः? संख्याव्ययादेः परः कृतसमासान्तः यः पथशब्दः वर्तते। तथा चेत् संख्याव्ययम् इत्यत्र संख्याव्ययमादिः इत्यत्र कर्मधारयः आश्रयितुं युज्यते, क्लेशो नास्ति। नाम संख्याव्ययम् आदिः यदा भवति, संख्या आदिः यदा भवति, अव्ययम् आदिः यदा भवति, तदा तादृशात् आदिस्थात् नाम आद्यस्थाने स्थितात् संख्यावाचक शब्दात् अथवा अव्ययवाचक शब्दात् परः, यत संख्याव्ययादेः इत्यत्र पञ्चमी अस्ति, आम् संगतिः भवति। परः यः कृतसमासान्तः पथशब्दः सः नपुंसकलिङ्गे भवति इति अर्थः। अस्तु। अतएव तत्र दिग्योगपञ्चमी इत्युच्यते, परः इति शेषः। पथः, वार्तिके पथः इति उच्यते कृतसमासान्तात् अकारान्तात् प्रथमा। तत्र अकारान्तात् प्रथमा विभक्तिः वर्तते इति। क्व पथः इत्यत्र नाम कृतसमासान्तस्य, पथिन् इत्यत्र समासान्तं विधाय पथ इति अकारान्तत्वं लभ्यते। अतः एव वार्तिकार्थकरणसमये उक्तं पथशब्दः यः वर्तते कीदृशः? यदा सः संख्यातः परः भवति अथवा अव्ययतः परः भवति, तादृश नाम उत्तरपदत्वेन यदा प्रयुज्यते सः पथशब्दः, अथवा संख्यादिः यदा सः पथशब्दः भवति अथवा अव्ययादिः सः पथशब्दः यदा भवति तदा सः नपुंसकलिङ्गे भवति इति वक्तव्यम्। अतः वार्तिकस्य अर्थः कृतः तदाह संख्याव्ययादेः इति तत् दृष्टमेव। अग्रे कथयति परवल्लिङ्गतापवादः इति। परवल्लिङ्गतायाः, परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः इत्यस्य प्रकृते प्राप्तिः जायते, परन्तु तस्य अपवादत्वेन इदं तिष्ठति इत्यर्थः।
किमुदाहरणम् त्रिपथम् इति त्रयाणां पन्थानां समाहारः इत्येव खलु विग्रहः कर्तव्यः त्रयाणां न समाहारः नास्ति खलु अत्र त्रयाणां पन्थाः त्रिपथम् इति समाहारे तु तर्हि पूर्ववार्तिकेनैव सिद्धिः स्यात् कदाचित् यदि समाहारं विवक्षितं स्यात् विग्रहमूले एव कृतः खलु अहमेव भ्रान्तः त्रयाणां पन्थाः इति मूले एव विग्रहः कृतः खलु त्रयाणां पन्थाः त्रिपथं भवति तर्हि त्रि आं पथिन् सु इत्यवस्थायां समासान्तप्रत्ययं कथयति किम् ऋक्पूरब्धूः पथामानक्षे इति अप्रत्ययः अतः त्रिपथिन् सुब्लुक् इत्यादिकं विधाय त्रिपथिन् अ लोपः न स्तद्धिते इत्यनेन इन् इत्यस्य लोपः भवति त्रिपथ त्रिपथ सु त्रिपथ इत्यवस्थायां पथसंख्याव्ययादेः इत्यनेन नपुंसकत्वम् नपुंसकत्वे सति सु अं पूर्वरूपं त्रिपथम् इत्येव तत्र उच्यते तर्हि त्रयः जनाः ये गच्छन्तः सन्ति तेषां यः पन्थाः सः पन्थाः त्रिपथम् इत्युच्यते त्रयाणां पन्थाः इति विगृहीतत्वात् समाहारस्य तु नायं विषयः यतः समाहारश्चेत् तर्हि तत्र सनपुंसकम् इत्यनेन सिद्ध्येत खलु सनपुंसकम् इत्यनेन किमुक्तम् समाहारे द्विगुः द्वन्द्वश्च प्रकृते तु समाहारद्विगुः नास्ति समाहारद्विगो भिन्नस्थले अपि इदं भवतु तदर्थम् अयं वार्तिकारम्भः अत एव त्रयाणां पन्थाः इति विग्रहः क्रियते न तु त्रयाणां पथां समाहारः इति विग्रहः न क्रियते एवं विपथम् इत्यपि तस्य विग्रहः कथम् उक्तः विरूपः पन्थाः नाम अयं पन्थाः विरूपः अस्ति अस्य विलक्षणं रूपं वर्तते इति अस्य मार्गस्य तत्रापि समासान्तप्रत्ययः क्रियते विक्पूरब्धुः इत्यनेन अकारान्तत्वम् आयाति प्रकृतवार्तिकेन नपुंसकत्वं भवति अतः विपथम् इति रूपं सिद्धं भवति तत्र कथयति गतादयः प्रादयः गताद्यर्थे प्रथमया इति समासः क्व विपथम् इत्यत्र अपि च त्रयाणां पन्थाः इत्यत्र तु षष्ठीसमासः अस्ति एव खलु षष्ठी तत्पुरुषसमासः तत्र अत्र च अत्र नाम विपथम् इत्यत्र तु गतादयः प्रादयः गताद्यर्थे प्रथमया इत्यनेन वार्तिकेन समासः इत्यर्थः अतः विपथम् इति सिद्ध्यति अग्रे कथयति मूले किम् कृतसमासान्तनिर्देशान्नेह सुपन्थाः अतिपन्थाः इति नाम वार्तिके तत्र समासान्तनिर्देशः कृतः वर्तते पथः इति तत्र षष्ठीविभक्तेः एकवचनं नास्ति परन्तु पथिन् शब्दस्य समासान्त प्रत्ययः अच वा अ वा इति समासान्तप्रत्ययद्वारा ऋक्पूरब्धुः इत्यनेन तत्र सत्यम् अ इत्येव समासान्तप्रत्ययः समासान्तप्रत्ययविधानेन पथ इति शब्दः यः निर्मितः भवति तस्य निर्देशः वार्तिके कृतः वर्तते अतः प्रकृतनपुंसकविधानं तत्रैव प्रवर्त्स्यति यत्र पथिन् शब्दः समासान्तः वर्तते नाम समासान्तत्वेन अकारान्तत्वं यत्र पथिन् शब्दस्य अस्ति यथा गत उदाहरणद्वये अस्माभिः दृष्टमेव त्रिपथं विपथम् इत्यादिषु तत्र कथयति
नाम यत्र तु पथशब्दः न लभ्यते समासान्तप्रत्ययत्वात्, नाम समासान्तप्रत्ययः न भवति पथिन् शब्दात्, तत्र तु इदं नपुंसकत्वं न प्रवर्तते, तत्र तु तत्र तु पुल्लिङ्गत्वमेव भवति पर्वल्लिङ्गता द्वारा, पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन। अस्तु, तर्हि क्व समासान्तः न भवति इति चेत् तदग्रे व्याख्यात्र सूच्यते। किम् उदाहरणद्वयं तद्वर्तते, सुपन्थाः अतिपन्थाः, अतएव च तत्र उक्तं किं कृतसमासान्तनिर्देशात् न इह, नाम वार्तिके समासान्तस्य निर्देशः कृतः, अतः यत्र अयं पथिन् शब्दः समासान्तः न भवति तत्र तु नपुंसकत्वं न, तत्र तु परवल्लिङ्गता एव वक्तव्या इत्यर्थः। एवञ्च सुपन्थाः अतिपन्थाः इत्यत्र शोभनश्चासौ पन्थाः इति खलु विग्रहः क्रियते, सुपन्थाः इत्यत्र। अपि च अतिपन्थाः इत्यत्र पन्थानम् अतिक्रान्तः एवं विग्रहः कर्तव्यः। अतः तत्र समासादि सुब्लुक् इत्यादिकं सर्वं विधाय सुपथिन् इति शब्दः सुपन्थाः इत्यस्य लभ्यते इति अवस्था, अतिपथिन् इत्यस्य च अतिपन्थाः इत्यस्य च अतिपथिन् इति अवस्था लभ्यते। तर्हि सुपथिन् अतिपथिन् इत्यवस्थायां स्वतीपूजायाम् इति समासः भवति उभयत्रापि। यतः सुपथिन् इत्यत्र सु इति आदौ वर्तते, अतिपन्था इत्यत्र अति इति आदौ वर्तते, अतः तत्र स्वतीपूजायाम् इत्यनेन समासः भवति। तच्च समासविधानं पठनीयमस्ति अग्रे, इतोपि न पठितं खलु। तत्पुरुषप्रकरणस्य कथं तत्र विग्रहः कर्तव्यः? शोभनः पन्थाः, सत्यं पूर्वं न पठितं खलु, अथवा पठितं वा इति न स्मरामि, एकवारं द्रष्टव्यम्। वार्तिकमिदं किल, वार्तिकं न सूत्रमेव वा इति। स्वतीपूजायाम् इति समासः, समासविधानम् उच्यमानो वर्तते एतेन। कथं समासविधानं स्वतीपूजायाम् इत्यनेन उच्यते? प्रकृते कु अपि च एतद् किमिति सु अपि च अति, अनयोः कुगतिप्रादयः इत्यनेनैव समासः सम्भवेत् वा इति। प्रकृते तु अतिपन्थः इत्यत्र तु अत्यादयः क्रान्ताद्यर्थे द्वितीयया, पन्थानम् अतिक्रान्ताः इत्यनेन। सुपन्थाः इत्यत्र समासविधानं कुगतिप्रादयः इत्यनेन न वक्तुं शक्येत वा? एकक्षणं, स्वतीपूजायाम् इति अस्माभिः पूर्वं पठितं वा न वा इति न स्मर्यमाणमस्ति। एकवारं स्वसुश्चः स्वागतादीनाञ्च इति, एतादृशं तु किमपि सूत्रम् अस्ति वा इति नास्ति खलु, अथवा अग्रे विधानं पठिष्यते वा इति। स्वती न इदं सूत्रमपि नास्ति, तर्हि कुतः इदं प्रकृते ग्रन्थकारेण उपात्तं स्वतीपूजायाम् इति समासः उच्यते। स्वतीपूजायाम् इति वचनं सकृत् द्रष्टव्यं क्व इति। तत्त्वबोधिन्याम् अस्मिन् विषये विचारः कृतः न दृश्यते।
अस्ति अस्ति खलु? हा हा अस्ति अस्ति, तत्त्वबोधिन्याम् अस्ति भोः। सुपन्थाः अतिपन्थाः इति न पूजनात् इति समासान्तनिषेधः। समासान्तसन्दर्भे क्वचित् अयं नियमः स्यात्। कः? स्वतीपूजायाम् इति। अग्रे कथयति, अत्रापि कथयति तन्तु न पूजनात् इति समासान्तनिषेधः। नाम समासान्तस्य प्रकृते निषेधः जायते, समासान्तप्रत्ययः न भवति। कः? ऋक्पूरभ्रूः इत्यनेन यः समासान्तः विधीयते। सत्यं, परन्तु स्वतीपूजायाम् इति समासविधानं यद् उच्यमानं वर्तते तद् अग्रे पठनीयमस्ति वा इति तत्र अस्ति संशयः। सद्यः क्षणमेकम् अहं प्रकरणविशेषं तत्र पश्यन्नस्मि। तद्दृष्ट्वा एव वयम् अत्र निर्णयं स्वीकुर्मः। नाम कम आशयम् आदाय ग्रन्थकारेण इदम् उक्तम्। स्वतीपूजायां कुत्र अस्ति? कौमुदीमेव एकवारं सूक्ष्मेक्षिकया पश्यामि। तत्र इदं वचनं भवितुम् अर्हति। स्वती ऊर्जस्वति तत्रापि न। स्वती पूजायाम् नास्ति, सद्यः न स्फुर्यते। पश्यामः। अस्तु, एतद्वचनविषये किं स्वारस्यं? सु अति नाम सु इति अपि च अति इति पूजायां गम्यमानायां समस्यते। एतादृशं विधानं तत्पुरुषे तु अस्माभिः पूर्वं पठितं वा? कुगतिप्रादयः इत्यत्र एकवारं दृष्टिपातः कर्तुं शक्यते। तत्र किमपि तादृशं वचनम् अथवा विधानं पठितं वा इति। कुगतिप्रादयः तत्र कुपुरुषः इत्येव गतिश्च इत्यनुवृतवान्। अग्रे तत्र अन्यः प्रसङ्गः आरब्धः। अथवा सु अपि च अति इत्यनयोः अर्थविशेषः एव अनेन उच्यमानः अस्ति वा इति भाति। तथापि अस्तु, एकवारं तत्र उद्ग्रन्थे द्रष्टुं शक्यते। स्वतीपूजायाम् इत्यनेन समासः कथम्? टीकान्तरं पश्यामि चेत् तत्र कुगतिप्रादयः इत्यनेनैव समासः दृश्यते। अपरामपि एकां टीकां पश्यामि। पूर्ववत् अपथन् नपुंसकं जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम्। तत्र अग्रे फल्गुनी प्रोष्ठपदानां च नक्षत्रे पुण्यगुणाभ्यां क्लीवतेष्टा। सुपन्थाः अतिपन्थाः
इत्यत्र सुपन्थाः विग्रहः शोभनः पन्थाः प्रादिसमासः तदेव कुगतिप्रादयः इत्यनेन एव समासः। न पूजनात् इत्यत्र कश्चन किञ्चन वचनं भवितुम् अर्हति वा इति एकक्षणम् न पूजनात् इति निषेधः खलु क्रियते तत्र द्रष्टव्यम्। 2 to 7 एकक्षणम् 2 to 7 पृष्ठे अस्ति खलु सत्यं पठिष्यते न पठितम् अस्तु अन्वेषणे सति लब्धम्। तत्र न पूजनात् इति अस्माभिः सर्वसमासशेषप्रकरणे पठिष्यते। पूजनार्थात् परेभ्यः समासान्ताः न स्युः इति उच्यते। सुराजा अतिराजा इति तत्र उच्यते अग्रे किं स्वस्तिभ्यामेव नेह परमराजः पूजनात् तत्र नियमपरकमिदं वार्तिकं वर्तते। किं स्वस्तिभ्यामेव नाम स्वस्तिभ्यां परः यः राजन् शब्दः तस्माद् एव इत्यर्थः। किम् समासान्तस्य निषेधः। न पूजनात् इत्यनेन किं क्रियते? न पूजनात् इत्यनेन सूत्रेण पूजनार्थात् परेभ्यः समासान्ताः न स्युः। अतएव सुराजा अतिराजा इत्यत्र समासान्तः प्राप्तः परन्तु तस्य समासान्तस्य निषेधः क्रियते। तत्र नियमः क्रियते नाम स्वतिभ्यामेव नाम सु इत्यस्मात् परः यः पूजनार्थकः वर्तते अपि च अति इत्यस्मात् परः यः पूजनार्थकः वर्तते तस्मादेव समासान्तस्य निषेधः। एवं खलु? यत्र तु सु अपि च अति इत्यस्मात् भिन्न शब्दः इति सु अति इत्यस्मात् भिन्न शब्दः यः वर्तते ततः परे यदि पूजनार्थकः शब्दः वर्तते ततः तु समासान्तः प्रत्ययः भवत्येव। अतः परमराजः इत्यत्र समासान्तः भवत्येव। तथा चेत् प्रकृते पश्यामः किमस्ति सुपन्थाः अतिपन्थाः तर्हि अत्र पथिन् यः शब्दः वर्तते सः शब्दः पूजनार्थकः स्वीकृतश्चेदपि तत्र समासान्तनिषेधः न पूजनात् इत्यनेन प्रवृत्तश्चेदपि स्वतिभ्यामेव तत्र स्वतिभ्यामेव यद् उच्यमानं वर्तते खलु नाम सु अपि च अति इति यदा पूर्वं भवति प्रकृते सु अपि च अति इति पूर्वपदत्वेन अस्ति तस्मादेव समासान्तस्य निषेधः वक्तव्यः इति तेन उच्यते। केन? स्वतिभ्यामेव इति यद् वार्तिकं पठिष्यते क्व सर्वसमासशेषप्रकरणे नाम समासान्तनिषेध विषयः सः वर्तते वस्तुतः कः समासान्तनिषेध नियमविषयः सः वर्तते कः स्वतिभ्यामेव यच्च प्रकृते एतेन स्वतीपूजायाम् इत्यनेन इति वचनेन उच्यमानं वर्तते सः न समासविषयः। अतः
प्रकृते स्वती पूजायाम् इति यद् उच्यमानं वर्तते ग्रन्थकारेण व्याख्यात्रा यद् उच्यमानं वर्तते तत्तु न युज्यते भोः। स्वती पूजायाम् इति वचनं सुतरां कथञ्चिदपि समासविधायकं नास्ति, अपि तु तत्र समासान्तनियामकं वर्तते। अतः एतेन वचनेन अत्र भ्रान्तिः जायमाना वर्तते। समासस्तु अत्र कुगतिप्रादयः इत्यनेन प्रादिसमासः एव वक्तव्यः। क्व सुपन्थाः इत्यादिषु सुराजा इत्यादिषु अपि तत्र प्रादिसमासः एव वक्ष्यति अग्रे गत्वा। सुशोभनः राजा इति प्रादिसमासः इति। अतः प्रकृते स्वतिपूजायाम् इति समासः नाम इति समासविधानं यद् उच्यमानं वर्तते ग्रन्थ व्याख्यात्रा तत्परिष्करणीयं भोः। तत्परिष्करणीयम्। आम्, न पूजनात् इति समासान्त निषेध सन्दर्भे तस्य चारितार्थ्यम् अस्ति, तद् वयम् अग्रे पठिष्यामः। नाम न पूजनात् इति समासान्त निषेधः कर्तव्यः, स च निषेधः तदैव कर्तव्यः यदा सु इति पूर्वं भवति, अपि च अति इति पूर्वं भवति। कस्मात् पूजनवाचकात् शब्दात् पूर्वम् तस्य नियामकं तद्। अतः महान् भ्रमः एतेन व्याख्यातुः वचनेन उत्पादितः। अस्तु, एतादृशानि वचनानि मध्ये मध्ये अपेक्षितानि सन्ति, अत एव अस्माकमपि टेक्स्चुवल् क्रिटिसिसम् भवति। पाठसमालोचनं वा अथवा तत्र किम् एकवारम् अत्र पाठभेदमपि पश्यामि, सत्यं तदपि आवश्यकं। नाम मनोरमा बालमनोरमा पाठभेदमपि पश्यामि। बालमनोरमा पाठे अपि एवम् अन्यत्रापि एवमेव अस्ति वा इति एकवारं लोपः सुपन्थः स्वतीपूजायाम् इति समासः इत्येव लिखितमस्ति। तत्रापि न युज्यते खलु, कथं युज्येत? समासः अत्र कुगतिप्रादयः इत्यनेन एव भवति। स्वतीपूजायाम् इति न पूजनात् इत्यस्य नियामकं वर्तते। अतः इदं परिष्करणीयम्। तथापि श्रोतारः अत्र स्वारस्यान्तरम् अथवा व्याख्यानान्तरेण अत्र समासविधानं यद् व्याख्यात्रा उक्तं वर्तते तत्र किमपि सङ्गतिं प्रतिपादयितुं काञ्चित् युक्तिं पश्यन्ति तर्हि अवश्यं मां सूचयन्तु इति प्रार्थये। भवतु, अद्य एतावदेव। अग्रे वयम् अग्रिमं वार्तिकं स्वीकृत्य उपस्थिताः भविष्यामः। सामान्ये नपुंसकम् इति। सद्यः अत्रैव मङ्गलम्। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। तिष्ठामः।